अथ पञ्चदशोऽध्यायः श्रीभगवानुवाच ऊर्ध्वमूलम् अधःशाखम् अश्वत्थम् प्रागुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृताः तस्य शाखाः गुणप्रवृद्धाः विषयप्रबलाः अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके सङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययम् तत् तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमम् मम ममैवांशो जीवलोके जीवभूतः सनातनः मनश्चष्टानि इन्द्रियाणि प्रकृतिस्थानि कर्म
पश्यति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरगा गृहीत्वैतानि सम्याति वायुः गन्धानि वाशयात् रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयान् उपसेवते पश्यन्ति ज्ञानचक्षुषः यदादित्यगतं तेजो जगद्भासयते अखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् कामाविश्य च भूतानि धारयाम्यगमोजसा पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्।
सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैः अहमेव वेद्यो वेदान्तकृत् वेदविदेव चाहम् द्वाविभौ पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थो अक्षर उच्यते पुरुषस्तु अन्यः परमात्मेति उदाहृतः यो लोकत्रयम् आविश्य विभक्ति अव्ययः ईश्वरः अतोऽस्मि लोके वेदे च प्रथितः पुरुषो सम्मूढो जानाति पुरुषोत्तमम् स सर्ववित् भजति माम् सर्वभावेन भारत गुह्यतमं शास्त्रम् इदम् उक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः।